प्यारे विद्यार्थियों, जैसा कि आप सभी जानते हैं कि हम यहाँ एकादश कक्षा के संस्कृत पाठ्य पुस्तक से एक एक पाठ्य विषय का आलोचना कर रहे हैं। आज हम एक ऐतिहासिक विषय की उपस्थापना कर रहे हैं। प्रस्तुत पाठ महर्षि अरविंद द्वारा संस्कृत में प्रणीत खंड काव्य भवानी भारती से संकलित किया गया है। जीवन के प्रारंभिक चरण में अरविंद घोष महान क्रांतिकारी तथा राष्ट्रभक्त के रूप में उभरे। वह सशक्त क्रांति के समर्थक थे। ब्रिटिश सरकार ने उन्हें अलीपुर बम केस का अपराधी मानकर सन 1906 ईस्वी में अलीपुर कारागार में बंदी बना दिया। कारावास की इसी अवधि में एक रात को उन्होंने स्वप्न में वंदनी भारत माता का दर्शन कर भावाविष्ट हो उठे। उनकी मनोदशा में कवि ने इस ओजस्वी तथा राष्ट्रीय भावना से प्रेरित होकर शतक काव्य का प्रणयन किया। इस रचना में महाकवि अरविंद ने भारत माता को महाकाली, महालक्ष्मी एवं महासरस्वती के रूप में निरूपित किया है। जीवन के उत्तरार्ध में महर्षि अरविंद वेदों के व्याख्याता, महायोगी, महाकवि, परम राष्ट्रभक्त एवं महान दार्शनिक के रूप में विश्व मंच पर प्रतिष्ठित हुए। प्रस्तुत पाठ में भारत जननी परतंत्रता एवं अज्ञान रूपी अंधकार के बंधनों में जकड़ी अवमाननाग्रस्त अपनी संततियों को उनके स्वर्णिम इतिहास का स्मरण कराते हैं। उन्हें प्रेरित करती है कि वे अपनी निद्रा का त्याग करें तथा अपने पराक्रम से राष्ट्र को पराधीनता के बंधन से मुक्त कराएं। तो ये कार्यक्रम शाश्वती प्रथम भाग एकादश वर्गाय संस्कृतस्य पाठ्यपुस्तकम के सप्तम पाठ संतति प्रबोधनम से ली गई है। इसी अध्याय को सरल भाषा में समझाने के लिए हमारे साथ आज उपस्थित हैं डॉक्टर निर्मला पाणिग्राही। सुप्रभातम। अद्य संस्कृत कक्षायाः अस्मिन् कालांशे भवतां भवतीनां च स्वागतम्। प्रियांशः छात्राः सर्वे कुशलिनः वा? अस्तु, अधुना पाठस्य प्रारम्भं कुर्मः। भवन्तः सर्वे भवतां संस्कृतपाठ्यपुस्तकस्य सप्तमपाठं सन्ततिप्रबोधनं कृपया उद्घाटयन्तु। अद्य अस्माकं पाठविषयः भवति सन्ततिप्रबोधनम् इति। पाठमिदं महतां स्वतन्त्रतासङ्ग्रामिणां महर्षि अरविन्दमहोदयानां रचनमेव। तेन प्रणीतस्य भवानी भारत इत्याख्यस्य खण्डकाव्यस्य अनुदितः भागः वर्तते सन्तति प्रबोधनम्। श्री अरविन्द महोदयाः प्रमुखजननायकः आसन्। अस्माकं राष्ट्रस्य स्वतन्त्रतायै ते बहु प्रयासं कृतवन्तः। एतदर्थम् आङ्ग्लशासकानां क्रोधभाजः अपि आसन्। तेषां विरुद्धाचरणं कृत्वा बहुवारं ते कारावासं स्वीकृतवन्तः। तेषाम् इच्छा आसीत् यत् यदि सर्वे भारतीयाः एकत्रीभूय स्वतन्त्रतासङ्ग्रामे स्वयोगदानं प्रयच्छेयुः तर्हि इयं पराधीना स्थितिः अस्माकं देशस्य अनायासेन दूरीभूता स्यात्। भवन्तः सर्वे जानन्ति, भारतदेशः अस्माकं माता एव। यदा भारतमाता पराधीना आसीत् तदा बहु पीडा समक्षं करोति इति अरविन्दमहोदयस्य अभिप्रायः आसीत्। अतः भारतमातां स्वतन्त्रं कर्तुं भारतीयाः यथा सक्रियाः स्युः, भारतमातृकायाः कृते च किञ्चित् कुर्युः इति अरविन्दमहोदयस्य आह्वानम् आसीत्। अतः अस्यां कवितायां पराधीना भारतमाता स्वकीयसन्ततीनाम् आह्वानं कथं करोति इत्यस्मिन् विषये कविरूपेण अरविन्दमहोदयेन अयं विषयः प्रणीतः। अधुना अस्य पाठस्य प्रथमश्लोकं पश्यामः। प्रथमश्लोकः भवति सान्द्रं तमिस्रावृतमार्तमन्धं विलोक्य तद्भारतमार्यखण्डं गुढारजन्या मरिभिर्विनष्टा माता भृशं क्रन्दति भारतानाम्। आदौ अस्य अन्वयः पश्यामः। अन्वयः भवति सान्द्रं तमिसावृतम् आर्तम् अन्धं
तत् भारतमार्यखण्डं गूढरजन्याम् अरिभिः विनष्टा विलोक्य भारतमाता भ्रूशं क्रन्दति। अधुना अत्र पदपरिचयं पश्यामः। सान्द्रम् इत्यस्य अर्थः भवति गहनं। सान्द्र शब्दस्य द्वितीया एकवचनरूपं भवति सान्द्रम्। तदनन्तरं तमिसावृतं, तमिश्रया आवृतं। तमिश्रा इत्यस्य अर्थः भवति अन्धकारः। तमिश्रया आवृतम् अर्थात् अन्धकाराच्छन्नं। विलोक्य बि उपसर्गपूर्वकं लुक् धातोः ल्यप् प्रत्ययेन विलोक्य पदं सिद्ध्यति। अस्य अर्थः भवति दृष्ट्वा। तद् भारतमार्यखण्डम् अत्र सन्धि वर्तते। तत् युक्तं भारतं युक्तम् आर्यखण्डम्। तदनन्तरं गूढा अर्थात् लुक्कायिता। रजन्यमरिभिर्विनष्टा रजन्यां युक्तम् अरिभिः युक्त विनष्टा। रजन्याम् अर्थात् रात्रौ, अरिभिः अर्थात् शत्रुभिः, विनष्टा अर्थात् लुण्ठिता। तदनन्तरं भ्रूशम् अर्थात् प्रचुरम् अत्यधिकं वा। अधुना पदपरिचयं समाप्तं। तदनन्तरं व्याख्यां प्रति गच्छामः। अस्य पदस्य भावार्थः कः इत्यस्मिन् विषये जानीमः। अर्थः भवति आङ्ग्लशासनकालः भारतीयानां कृते बहु कष्टकालः आसीदिति ज्ञायते। तदा अस्माकं न किमपि सम्मानं, पराक्रमः, स्वतन्त्रता च आसन्। ते अस्माकं अर्थात् आङ्ग्लशासकाः अस्माकं भाग्यनियन्त्रकाः अपि आसन्। स्वतन्त्रतया किमपि कर्तुं भारतीयानां कृते अवसरः नासीत्। शिक्षा, आर्थिकस्थितिः, सामाजिकस्थितिः एतेषां वशात् च भारतीयाः सुव्यवस्थिताः नासन्। स्वकीय आवश्यकतानां परिपूर्तये अस्माकं कृते न किमपि सौविध्यम् आसीत्। भारतीयानाम् एतादृशीम् अवस्थां दृष्ट्वा कविः भारतमाता मुखेन वदति यत् भारतवर्षं भारतमाता वा सम्पूर्णतया सान्द्र अथवा गहन अन्धकारे निमग्ना अस्ति। तस्याः चतुर्पार्श्वे स्वकीय विकासाय न कोऽपि मार्गः उन्मुक्तः आसीत्। अस्माकं देशः आर्यावर्तरूपेण प्रसिद्धः आसीत् इति भवन्तः जानन्ति। परन्तु इदम् आर्यस्थानं भारतवर्षम् अधुना अनग्रसरं निष्पेषितं च दृश्यते। भारतीयानाम् एतादृशीम् अवस्थां भारतमातुः कृते असह्य आसीत्। यतोहि सन्ततीनां निष्क्रियता, पौरुषहीनता, कष्टनिवारण उपायशून्यता च मातुः कृते पीडादायिन्यः आसन्। पुनश्च परिणामेन सा भारतमाता आङ्ग्लशत्रुभिः प्रपीडिता इति कविः भारतमातृमुखेन वदति। एतादृशीं दशायां भारतानां माता अस्माकं देशः वा लुक्कायिता, सन्ततीनां कष्टं च दृष्ट्वा निरवच्छिन्नरूपेण रुदति, क्रन्दति इति कवेः श्री अरविन्दस्य आशयः वर्तते। मन्ये प्रथमश्लोकस्य अर्थः सरलः भवतां कृते अस्ति इति। तदनन्तरं द्वितीयश्लोकं प्रति गच्छामः। द्वितीयश्लोकः भवति सनातनान्या उभयभारतानां कुलानि युद्धाय जयोस्तु नोभिः भो जागृतास्मि क्व धनुः क्व खड्गः उत्तिष्ठतोत्तिष्ठत सुप्तसिंहः। अत्र अन्वयं पश्यामः। अन्वयः भवति भारतानां सनातनानि कुलानि आह्वय जयः अस्तु नो भीः भो जागृतास्मि हे सुप्तसिंहः उत्तिष्ठत उत्तिष्ठत क्व धनुः क्व खड्गः। अत्र पदपरिचयः किमपि वर्तते तत् पश्यामः। सनातनानि कुलानि अर्थात् सनातनधर्मस्य वंशजान्, ये सनातनवंशे जन्मग्रहणं कृतवन्तः
अत्र सनातनानि कुलानि च द्वितीय विभक्तौ बहुवचने वर्तते। युद्धाय अर्थात युद्धं कर्तुम्, आह्वय आ उपसर्गपूर्वकं, हुए धातोः लोट् लकार मध्यम पुरुष एकवचने भवति आह्वय अर्थात आह्वानं कुरु। जयोस्तु जयः युक्त अस्तुः अत्र सन्धिः वर्तते अर्थात विजयः भवतु। भो भो इत्यस्य अर्थः भवति सम्बोधनसूचक अव्ययः। नो नो अर्थात नहि। भीः भी अर्थात भयः। जागृतास्मि अत्रापि सन्धि वर्तते जागृता युक्त अस्मि। उत्तिष्ठत उत्तिष्ठत अर्थात उत् उपसर्गपूर्वकं स्था धातोः लोट् लकार मध्यम पुरुष बहुवचने भवति उत्तिष्ठत। क्व क्व अर्थात कुत्र। अधुना व्याख्यां पश्यामः। अत्र कवि निष्क्रिय भारतीयानां अत्र कविः निष्क्रिय भारतीयान् सुप्तसिंहः इति नाम्ना भारतमातृमुखेन सम्बोधयति। कथं? यतोहि ते पशुराजसिंह इव बलवन्तः परन्तु अधुना निष्क्रियः। यथा सिंहः यदा सुप्तः अर्थात निद्रायां भवति कदापि अन्येषाम् उपरि आक्रमणं न करोति। आत्मनः कृते अत्यावश्यकं खाद्यान्वेषणमपि न करोति, अपितु बले सत्यपि बलहीनः इव निष्क्रियः तिष्ठति। तथैव भारतीयानाम् अवस्था अपि वर्तते। ते साहसिकाः परन्तु अस्मिन् समये ते निष्प्राणाः एव। अतः तेषां सुप्तबलं स्मारयितुं भारतमाता मुखेन कवि वदति, हे सुप्तसिंहाः इव भारतीयाः उत्तिष्ठत निद्रां त्यजताम्। कुत्र भवतां धनुरस्ति, खड्गः वा अस्ति शत्रुनाशाय? अहं भवद्भिः सह जागृता अस्मि, अतः भवद्भिः सह अहमपि युद्धयात्रां करिष्यामि। भीतिः मास्तु, सन्देहश्च मास्तु। अस्मिन् युद्धे अस्माकं जयः अवश्यं भविष्यति। भयस्य किमपि कारणं नास्ति, अपितु एतत् पुण्यकार्यं सम्पादयितुं भारतीयानां सनातनकुलानि अथवा वंशजान् उत्तराधिकारिणः वा आह्वय ते आगत्य अत्र अस्माकं सहायता कुर्वन्तु। अत्र कविः भारतीयानां सनातनकुलमिति रूपेण सम्बोधितवान्, अर्थात् भारतीयाः सनातनधर्मस्य उपासकाः सन्ति। यत्र विश्वभावनायाः प्रवाहः वर्तते। आहूतमिदं युद्धम् अन्येषां विनाशाय न, अपितु स्वकीय अधिकारान् प्राप्तुमेव उद्दिष्टम् अभिप्रेतं च वर्तते। अतः यथा सैन्यबलेन सह सेनानायकस्य अभिप्रेरणा आवश्यकी, तथैव कविः सेनानायिकारूपेण भारतमातरम् अधिष्ठाय भारतीयानाम् आह्वानं युद्धाय करोति।